प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम्। उपैति शान्तरजसं ब्रह्मभूतमकल्मषम्। प्रशान्त मनसं हि एनं योगिनं सुखम् उत्तमम्। उपैति शान्तरजसं ब्रह्मभूतम् अकल्मषम्। प्रशान्तमनसं ह्येनं प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम्। योगिनं सुखमुत्तमम्। उपैति शान्तरजसं उपैति शान्तरजसं ब्रह्मभूतमकल्मषम्। ब्रह्मभूतमकल्मषम्। प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम्। प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम्। उपैति शान्तरजसं ब्रह्मभूतमकल्मषम्। उपैति शान्तरजसं ब्रह्मभूतमकल्मषम्। प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम्। उपैति शान्तरजसं ब्रह्मभूतमकल्मषम्। प्रशान्तमनसं ह्येनं योगिनं सुखमुत्तमम्। उपैति शान्तरजसं ब्रह्मभूतमकल्मषम्।